प्यारे भक्तों, हिंदू धर्म में भगवान गणेश को विघ्नहर्ता के रूप में पूजा जाता है, जो कि बाधाओं को हटाने वाला माने जाते हैं। भक्त मानते हैं कि गणेश जी की पूजा से उनकी सभी इच्छाएं पूरी होती है और उनके जीवन की राह में आने वाली कठिनाई को दूर करते हैं। गणेश जी की पूजा के बिना किसी भी शुभ कार्य को संपन्न नहीं माना जाता है। इसीलिए बुधवार का दिन गणेश की पूजा के लिए विशेष महत्व रखता है। ज्योतिष शास्त्र के अनुसार बुधवार की सुबह भगवान शिव, पार्वती और गणेश की पूजा के बाद एक पवित्र मंत्र 108 बार जाप किया जाना चाहिए। इस मंत्र का जाप जीवन की सभी मुश्किलें दूर करता है। इस मंत्र को जाप करते समय सात्विक भावना को बनाए रखना बहुत जरूरी है। साथ ही मांस, मदिरा, क्रोध से परहेज करना भी महत्वपूर्ण है। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय नित्यबुद्धि नित्यनिर्याय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय नित्यबुद्धि नित्यनिर्याय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय नित्यबुद्धि नित्यनिर्याय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय नित्यबुद्धि नित्यनिर्याय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय नित्यबुद्धि नित्यनिर्याय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय नित्यबुद्धि नित्यनिर्याय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय नित्यबुद्धि नित्यनिर्याय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय नित्यबुद्धि नित्यनिर्याय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय नित्यबुद्धि नित्यनिर्याय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय नित्यबुद्धि नित्यनिर्याय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय नित्यबुद्धि नित्यनिर्याय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय नित्यबुद्धि नित्यनिर्याय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय नित्यबुद्धि नित्यनिर्याय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय नित्यबुद्धि नित्यनिर्याय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय नित्यबुद्धि नित्यनिर्याय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय नित्यबुद्धि नित्यनिर्याय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय नित्यबुद्धि नित्यनिर्याय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय नित्यबुद्धि नित्यनिर्याय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय नित्यबुद्धि नित्यनिर्याय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय नित्यबुद्धि नित्यनिर्याय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय नित्यबुद्धि नित्यनिर्याय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याच नित्यबुद्धि नित्यनिराय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याच नित्यबुद्धि नित्यनिराय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याच नित्यबुद्धि नित्यनिराय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याच नित्यबुद्धि नित्यनिराय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याच नित्यबुद्धि नित्यनिराय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याच नित्यबुद्धि नित्यनिराय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याच नित्यबुद्धि नित्यनिराय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याच नित्यबुद्धि नित्यनिराय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याच नित्यबुद्धि नित्यनिराय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याच नित्यबुद्धि नित्यनिराय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याच नित्यबुद्धि नित्यनिराय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याच नित्यबुद्धि नित्यनिराय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याच नित्यबुद्धि नित्यनिराय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याच नित्यबुद्धि नित्यनिराय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याच नित्यबुद्धि नित्यनिराय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याच नित्यबुद्धि नित्यनिराय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याच नित्यबुद्धि नित्यनिराय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याच नित्यबुद्धि नित्यनिराय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याच नित्यबुद्धि नित्यनिराय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याच नित्यबुद्धि नित्यनिराय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याच नित्यबुद्धि नित्यनिराय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याच नित्यबुद्धि नित्यनिराय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याच नित्यबुद्धि नित्यनिराय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याच नित्यबुद्धि नित्यनिराय नमोऽस्तु नित्यम्। त्रयीमयाय किल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याच नित्यबुद्धि नित्यनिराय नमोऽस्तु।